सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं
हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये
सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये
सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये
सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं
वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हितपापवृन्दं वाराणसीनाथं नाथनाथं श्री विश्वनाथं शरणं प्रपद्ये